अथ श्रीमद्भागवतमहापुराणे षष्ठस्कन्धे अष्टमोऽध्याय राजोवाच ययागुप्त सहस्राक्ष सवाहान् रिपुसैनिकान् क्रीडन्निवभिनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवंस्तन्ममाख्या हि वर्मनारायणात्मकम् यथाततायिनः शत्रून्येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः ैकमनाः शृणु विश्वरूप उवाच धौतां घृपाणिराचम्य स पवित्र उदङ्मुख कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचि यणमयं वर्म सन्नह्येद्भय आगते पादयो जानुनोरुोरुदरे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणायेति विपर्ययमथापि वा तत कुर्याद् द्वादशाक्षरविद्यया प्रणवादियकारान्तमङ्गुल्यङ्गुष्ठ पर्वसु न्यसे धृतय ओङ्कारम् विकारमनुमूर्धनी षकारम् तु भ्रुवोर्मध्येणकारम् शिखया दिशेत् वेकारम् नेत्रयोर्युञ्ज्यान्नकारम् सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद् सविसर्गं सविसर्गम् पठन्तम् तत्सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे मम इति आत्मानं परमं ध्याये ध्येयं षट्शक्तिभिर्युतम् विद्या तेजस्तपो मूर्तिमिमम् विदध्यान् मम सर्व रक्षाम् न्यस्ताङ्घ्रि पद्म दरारि चर्मासि गदेषु चापपाशान् दधानोष्ट बाहु जलेषु माम् रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु मनोव्यात् त्रिविक्रमखेवतु विश्वरूप दुर्गेष्वटव्याजिमुखादिषु प्रभु पायान्दृसिंहोऽसुरयूधपारि विमुञ्चतो यस्य महाटः दिशो विनेदुर्ण्यपतं गर्भाः रक्षत्वसौ माध्वनि यज्ञकल्प स्वदंष्ट्रयो नीतधरोवराः रामो द्रिकूटेश्वथ विप्रवासे स लक्ष्मणो व्याद भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायण पातु नरश्च हासात् दत्तस्त्वयोगादध योगनाथ पायाद् गुणेश कपिलकर्म बन्धात् सनत्कुमारो वतु माम् पथि देवेलनात् देवर्षिवर्य पुरुषार्चनान्तरात् कूर्मो हरिर्माम् निरयादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्याद् द्वन्द्वाद् भयादृशभो निर्जितात्मा यज्ञश्च जनान्ता बलो गणात् क्रोधवशादहीन्द्र द्वैपायनो भगवान प्रबोधाद् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किक् कालमलात् प्रपातु धर्मावनायोरुकृतावतार माम् केशवो गदया प्रातरव्याद् गोविन्द आसङ्गवमातवेणु नारायणप्राह्ण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणि देवोपराह्णे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम् दोषे घृषीकेश उतार्धरात्रे निशीध एकोवतु पद्मनाभ श्रीवत्स पररात्र ईश प्रत्यूष ईशोऽसिधरो जनार्दन दामोदरो व्यादनुसन्धिम् प्रभाते विश्वेश्वरो भगवान् कालमूर्ति चक्रम् युकान्तानलतिग्मनेमि भ्रमत् समन्ताद् भगवत् प्रयुक्तम् दन्दग्धि दन्दग्ध्यरिसैन्यमाशु कक्षम् यथा तसखो हुताश गदेशनि स्पर्शन विस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढ्यजित प्रियासि कूष्माण्ड वैनायक भूतग्रहांश्चूर्णय चूर्णयारीन् त्वम् यातु प्रेत पिशाच विप्रग्रह घोर दृष्टी दरेन्द्र विद्रावय कृष्ण पूरितो कम्बयन् त्वम् तिग्मधारासि वरारि सैन्यमीश प्रयुक्तो मम चक्षुंषि चर्मन् शत चन्द्र छादय हर पाप चक्षुषाम्